सद्मनां पतये नमो नमः शहमानाय निर्व्याधनयां व्याधिनीनां पतये नमो नमो निखङ्गिणे ककुभायस्तेनानां पतये नमो नमो निचेरवे परिचरायारण्यानां पतये नमो नमो वञ्चते परिवञ्चते सायूनां पतये नमो नमो निखङ्गिणाय गुदिमते दुष्कराणां पतये नमो नमः श्रिताभ्यो दिभागुंशद्भ्यो स्मृतां पतये नमो नमो शिवद्भ्यो नगरटञ्चरभ्यो विकृन्तानां पतये नमः नमो श्रीखणिगिरिजराय कलञ्चानां पतये नमो नमः एकमद्भ्यो धनवाय विश्वभो नमो नमः यातनवानेभ्यः प्रतिदधाने विश्वभो नमो नमः यच्छद्भ्यो सद्विश्वभो नमो नमो विसृजद्भ्यो विद्युद्विश्वभो नमो नमः सुपद्भ्यो जागृद्विश्वभो नमो नमः शयानेभ्यः आसीने विश्वभो नमो नमस्तिष्ठद्भ्यो धावद्विश्वभो नमो नमः सभाभ्यः सभापतिविश्वभो नमो नमो स्वेभ्यो सुपतिविश्वभो नमो नमः याभ्याधनेभ्यो विधिन्ति विश्वभो नमो नमो गुणागस्त्रिगुंहते विश्वभो नमो नमो गणेभ्यो गणपति विश्वभो नमो नमो व्रातेभ्यो व्रातपति विश्वभो नमो नमो घृत्सेभ्यो घृतपति विश्वभो नमो नमो विरूपेभ्यो विश्वरूपे विश्वभो नमो नमः सेनाभ्यः सेनानि विश्वभो नमो नमो रथेभ्यो रथे विश्वभो नमो नमः क्षत्रिभ्यः शङ्ग्रहृति विश्वभो नमो नमो महद्भिर्भगे विश्वभो नमः नमस्तक्षद्भ्योर्थकारे विश्वभो नमो नमः कुलालेभ्यः कनमाले विश्वभो नमो नमो निखादेभ्यः मुनिष्टे विश्वभो नमो नमः स्वनेभ्यो मृगये विश्वभो नमो नमः अश्वभ्यः सुद्विश्वभो नमो नमः भवाय च रुद्राय च नमः शर्वाय च पुष्पदये च नमो नीलग्रीवाय च श्रीकण्ठाय च नमः कपदने च विपकेशाय च नमः सहस्राक्षाय च शतधनवने च नमो गिरीशयाय च सविष्टाय च नमो मेढोष्टमाय च एकमते च नमो हर्षवाय च वामनाय च नमो प्रियते च वर्खीयसे च नमो वृद्धाय च सप्रधे च नमो गयाय च प्रथमाय च नमः सवेजाजिराय च नमः सिद्ध्याय च सिद्ध्याय च नमो रम्याय च वसवन्याय च नमो नादयाय च दिव्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च अपरजाय च नमो मध्यमाय च पुल्भाय च नमो जघन्याय च धन्याय च नमः सोभ्याय च प्रतिसर्याय च नमो याम्याय च क्षम्याय च नमः श्लोक्याय च अवसान्याय च नमो वर्जाय च खल्याय च नमो वन्याय च वक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः सुखेनाय च सुरसाय च नमः सूराय च उभेदिने च नमो बिल्मिने च कौचिने च नमो बर्मिणे च वरोधिने च नमः स्तुताय च स्तुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च ब्रह्मप्रसाय च नमो निखङ्गिणे च प्रतिमते च नमः स्तिक्ष्णे भवे च आयुधने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च वृत्याय च नमः काट्याय च नप्याय च नमः कुल्याय च सरस्याय च नमो नादेयाय च वैशन्ताय च नमः कुप्याय च आवट्याय च नमो विद्याय च तप्याय च नमो मेघ्याय च वृत्याय च नमो वर्ख्याय च वर्ख्याय च नमो वात्याय च रघ्म्याय च नमो वास्तव्याय च वास्तवाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगवे च पुष्पदये च नमो गुराय च भीमाय च नमो ग्रीवधाय च दूरीवधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षभ्यो हृगेसेभ्यो नमस्ताराय नमः शम्भवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवतराय च नमः पारजाय च वारजाय च नमः प्रतरणाय च उत्तरणाय च नमः तीर्थ्याय च कुल्याय च नमः शक्त्याय च खैन्याय च नमः सिकत्याय च प्रवाहजाय च नमः पिकंसलाय च क्षाणाय च नमः कप्रदिने च पुलस्तये च नमः हिरण्याय च प्रपथ्याय च नमः व्रज्याय च गोष्ठ्याय च नमः स्थल्प्याय च गह्याय च नमः मृतज्याय च नमः च नमः काट्याय च गोरेष्ठाय च नमः सत्याय च हरत्याय च नमः पापुंसप्याय च रजस्त्याय च नमो लोप्याय च वल्प्याय च नमो रुव्याय च सुरव्याय च नमः परणाय च प्रणसदाय च नमः उद्गुर्माणाय च अभिकृते च नमः खिदते च प्रखिदते च नमो विकृते धनुकृते विश्वभो नमो नमो हरिकेभ्यो देवाय